केवलात्मानम् भास्वन्तम् वेदविग्रहम् याज्ञवल्क्यम् मुनिश्रेष्ठम् जिष्णुम् हरिहरप्रभम् जितेन्द्रियम् जितक्रोधम् सदा ध्यानपरायणम् आनन्दनिलयम् वन्दे योगानन्दमुनीश्वरम् प्रणम्याद्यम् दिनमणिम् योगीश्वरशिरोमणिम् सर्वज्ञम् याज्ञवल्क्यम् तच्छिष्यम् कात्यायनम् मुनिम् ॐ गणानाम् त्वा गणपादिज्ञे हवामहे प्रियाणाम् त्वा प्रियपादिज्ञे हवामहे हीनाम् त्वा आदितिपतिज्ञे हवामहे वसो मम ॐ श्रीमहागणपतये नमः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवापुतोतगिषाभे नमः बाहुभ्यामुतते नमः या ते रुद्रशिवा तनोरघोरापापकाशिनी तया नस्तन्भासन्तामया गिरीशन्ताभिचाकशीः यामिषम् गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गेरित्रताम् कोरुमाहिज्ञसीः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्चावदामसि यथा नः सर्वमिज्जगदयक्ष्मग्ने सुमना असत् अध्यावोजदधिभक्ता प्रथमो नैयव्योऽभिषक् अहेयज्ञश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यो धराचीयः परा आसुरा असंयस्ताम्रो आरुण उत बभ्रस्सो मङ्गलाः ये चैनज्ञे रुद्राभितो दिक्षुश्रिताः सहस्रसो वैशाग्ने हेलायीमहे असंयो वसक्पातिनीलग्रीवो विलोहितः उतैनम् गोपा दृश्यन्न दृश्यन्नुदहार्यस्य दृष्टो मृळयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय भीलुषे अथो ये अस्य सत्त्वा नो हन्तेभ्यो करन्नमाः प्रमुञ्च धन्वानस्त्वमुभयोराज्ञोर्ज्याम् याश्च ते हस्तयिषाभः भागवोपपा विद्यन्दनुः कपर्दिनो विशल्यो बाणावाम् उत अनेसन्नस्य या इषाव आभुरस्य निषङ्गधिः परीते धन्वानो हेतिरस्मान् वृणक्तु विश्वताः अथो ययीषु धिस्थभारे अस्मन्निधे हितम् याते हेतुम् मे लुट्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्तमायक्ष्मया परीभुजा अवदत्यधनुष्वग्ने सहस्राक्षसते एषुधे निशीर्यशल्यानाम् मुखा शिवो नः सुमना भव नमस्त आयुधायानादताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वाने मानो महान्तमुतमानो अर्भकम् मानमुक्षन्तमुतमानामुक्षितम् मानो अवधीरपितरम् मोतमातरम् मानप्रियास्तन्वो रुद्ररीरिषः मानस्तोकेतना ये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः
मानो वीरान् रुद्रभामिनो आवधीर्हविष्पन्तः सदमित्वा आहवामहे नमो हिरण्यबाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमः नमः सष्विञ्जराय त्विषीमते पथीनाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमः नमो बभ्रुषाय अव्याधिनेन्नानाम् पतये नमो नमो भवस्य हेत्यै जगताम् पतये नमः नमो रुद्राय आततायिने क्षेत्राणाम् पतये नमो नमः सूताय जीवनानाम् पतये नमः नमो रोहिताय स्तपताये वृक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् पतये नमः नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमः उच्चैर्घोषाय क्रन्दयते भक्तीनाम् पतये नमः नमः कृत्स्नायताय धावते सत्त्वानाम् पतये नमो नमः सहमानाय व्याधिनीनाम् पतये नमः नमः ककुभाय निषङ्गिणे स्तेनानाम् पतये नमो नमो निचेरवे परिचरायारण्यानाम् पतये नमः नमो वञ्चते परिवञ्चते स्तार्यूणाम् पतये नमो नमो निषङ्गिणायषु धिमते तस्कराणाम् पतये नमः नमः सृकायेभ्यो जिगा अग्नेभ्यो मुष्णताम् पतये नमो नमो शिवभ्यो नक्तञ्चरभ्यो विकृन्तानाम् पतये नमः नमः उष्णीषिणे गिरिचराय कुलञ्चानाम् पतये नमो नमः इषुमभ्यो धन्वायिभ्यश्च भो नमः नमः आतन्भानेभ्यः प्रतिदधानेभ्यश्च भो नमो नमः आयच्छद्भ्योऽस्यद्भ्यश्च भो नमः नमो विसृजद्भ्यो विद्यद्भ्यश्च भो नमो नमः स्वपद्भ्यो जाग्रभ्यश्च भो नमः नमः शयानेभ्य आशीनेभ्यश्च भो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च भो नमः नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमोऽश्वेभ्योऽश्वपतिभ्यश्च भो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च भो नमो नमः उगणाभ्यस्तृग्भ्यश्च भो नमः नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च भो नमः नमो गृत्सेभ्यो गृत्सपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमः नमः सेनाभ्यः सेनानिभ्यश्च भो नमो नमो रथिभ्यो अरथेभ्यश्च भो नमः नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च भो नमो नमो महद्भ्यो अर्भकेभ्यश्च भो नमः नमस्तक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमः नमो निषादेभ्यः पुञ्जिष्टेभ्यश्च भो नमो नमः स्वनिभ्यो मृगयुभ्यश्च भो नमः नमः स्वभ्यः स्वपादिभ्यश्च भो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतागे च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने संयुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिभिष्टाय च नमो मेरुष्टमागशेषु मते च
नमो अक्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च सवृधे च नमो ग्रियाय च प्रथमाय च नम आशवे चाधिराय च नमः शीघ्र्याय च शीभ्याय च नम ऊर्म्याय च वस्त्वन्याय च नमो नाधेयाय च द्वीप्याय च नमो अज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय च वसाम्याय च नमावुर्वर्याय च कल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आसुषेणाय चासुरथाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धिष्णवे च प्रमृषाय च नमो निषङ्गिणे चेषु धिमते च नमस्तीक्ष्णेषावे चायुधिने च नमः स्वायुधाय च सुधन्वाने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नाधेयाय च वैशन्ताय च नमः कूप्याय च भट्याय च नमः ईध्याय च हप्याय च नमो मेघ्याय च विद्युद्याय च नमो हत्याय च वश्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः सङ्गवे च पशुपताये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः सम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवताराय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः षष्ट्याय च फेन्याय च नमः सिगत्याय च प्रभाह्याय च नमः किज्ञशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तिने च नमः हिरण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्याय च नमस्तल्प्याय च गेह्याय च नमो हृद्याय च निवेष्ट्याय च नमः काट्याय च गह्वरेष्ठाय च नमः सुष्ट्याय च हरित्याय च नमः पाग्यहव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः पूर्व्याय च सूर्व्याय च नमः पन्नाय च पन्नसदाय च नमः उद्गुरमाणाय च भिक्षते च नमः आखिदते च प्रखिदते च नमः इषगद्भ्यो धनुष्कृद्भ्यश्च वो नमः नमो वक्किरिकेभ्यो देवानाभ्यहृदायेभ्यो
विचिन्वत्केभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः आनिर्हतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहिता आसाम् प्रजानामेषाम् पशूनाम् भेर्मोरोन्मोचनः किञ्चन मामते इमा रुद्राय तपसे एकपद्दिने अक्षयद्वीराय प्रभारामहे मतीः यथा समसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्नातुरम् याते रुद्रशिवा तनोः शिवा विश्वाः भेषजी शिवऋतस्य भेषजीतया नो जीवसे परीणो हेति रुद्रस्य वृज्यात् परिद्वेषस्य धर्मतिर्महीगात् अवस्थिरा भगवद्भ्यस्तनुष्वमेध्वस्तोकायतनायाय मृळा मीलुष्टमशिवातमशिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्तिम् वसा न आचरपिनाकम् बिभ्रदागहि विकीरिद्रविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रज्ञे हेतयोऽन्यमस्मन्निवापन्तु ताः सहस्राडिसहस्रसो बाह्वोस्तव हेतयाः तासामीशा नो भगवः पराचीनामुखा आकृति असङ्ख्याता सहस्राणि ये रुद्रा अधिभूम्याम् तेषा अग्ने सहस्रयोजने बधन्वानि तन्मसि अस्मिन्माहत्यार्णवेऽन्तरिक्षे भव अधि तेषा अग्ने सहस्रयोजने बधन्वानि तन्मसि नीलग्रीवाश्चितिकण्ठादिवग्ने रुद्रा उपश्रिताः तेषा अग्ने सहस्रयोजने बधन्वानि तन्मसि नीलग्रीवाश्चितिकण्ठाः सर्वा अधक्षमाचराः तेषा अग्ने सहस्रयोजने बधन्वानि तन्मसि ये वृक्षेषु षट्पिञ्जरानीनग्रीवापिलोहिताः तेषा अग्ने सहस्रयोजने बधन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपर्दिनाः तेषा अग्ने सहस्रयोजने बधन्वानि तन्मसि ये पथाम् पतिरक्षिणा ऐलभृदा आयुर्युधाः तेषा अग्ने सहस्रयोजने बधन्वानि तन्मसि ये तीर्थानि प्रचरन्ति श्रिकाहस्तानि शङ्गिणाः तेषा अग्ने सहस्रयोजने बधन्वानि तन्मसि येऽन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषा अग्ने सहस्रयोजने बधन्वानि तन्मसि य एतावन्तस्य भूया अग्नेशश्च दिशो रुद्रावीतस्थिरे तेषा अग्ने सहस्रयोजने बधन्वानि तन्मसि नमो अस्तु रुद्रेभ्यो ये दिवि येषाम् वर्षमिषावः तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु ते यन्विष्णो यश्च नो द्वेष्टितमेषाम् जम्भे दद्मः नमो अस्तु रुद्रेभ्यो येऽन्तरिक्षे येषाम् वातयिषावः तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु
ते यन्विष्मो यश्च नोद्वेष्टितमेषाम् जम्भे दद्मः नमो अस्तु रुद्रेभ्यो ये पृथिव्याम् येषामन्नमिषवः तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेन मृळयन्तु तेन वन्तु ते यन्विष्मो यश्च नोद्वेष्टितमेषाम् जम्भे दद्मः ॐ नमो भगवते रुद्राय ॐ इमग्रस्तनमोर्जस्वन्तम् धयापाम् प्रपीनमग्ने शरीरस्य मध्ये उत्सञ्जुषस्व शतधारमर्वन् समुद्रियज्ञ सदनमावीशस्व घृतम् मीमिक्षे घृतमस्य यो निर्घृते श्रुतो घृतम् वस्य धाम अनुष्वधमावाहमादयस्व स्वाहा घृतम् वृषभवक्षि हव्यम् समुद्रादूर्मिर्मधुमाम् उदारदुपाग्रसुनासमामृतत्वमानट् घृतस्य नाम गुह्यम् यदस्ति जिह्वा देवानाममृतस्य नाभिः वयम् नाम प्रब्रवाम घृतस्यास्मिन् यज्ञे धारयामा नमोभिः उपब्रह्मासेण वच्छस्य मानम् चतुःशृङ्गोपमीर्गौरयेतत् 4 शृङ्गात्रयो अस्य पादात् 2 शीर्षे 7 हस्तासो अस्य 3 बद्धो वृषभोरवीति महो देवो मत्याम् आविवेश 3 आहितम् पणिभिर्गुह्यमानम् कवि देवासो घृतमन्वाविन्दन् इन्द्र एकग्र सूर्य एकम् जजानवेनादेकग्रस्वधया निष्ठतक्षुः ये हर्षन्ति हृद्या समुद्राक्षतौ राजा रिपुणानावचक्षे घृतस्य धारा अभिचाकशीमि हिरण्ययो वेतसो मध्या आसाम् सम्यक् स्रवन्ति सरितो रथेना अन्तर्हृदा मनसा पूयमानाः ये ते अहर्षन्त्योर्मयो घृतस्य मृगा इव क्षिपणोरीषामाणाः सिन्धो आरिव प्राध्वनेषु घनासो वातप्रमियपतयन्ति यक्वाः घृतस्य धारा अरुषो न वाजीकाष्ठाः भिन्दन्नूर्मिभिः पिन्वामानः अभिप्रावन्त समाने वयोषाः कल्याण्यस्मयामानासो अग्निम् घृतस्य धाराः समिधो न सन्तताजूषाणो हर्यति जातवेदाः कन्या इव वहतु मे तवाऊ अञ्जन्जाना अभिचाकशीमि यत्र सोमः सूयते यत्र यज्ञो घृतस्य धारा अभितत्पावन्ते अभ्यर्षत सुष्टुतिम् गव्यमाजिभस्मासु भद्रा द्रवीणानि धत्ता इमम् यज्ञन्नायत देवता नो घृतस्य धारा मधुमत्पवन्ते धामम् ते विश्वम् भुवनमधिश्रितवन्तः समुद्रे हृद्यन्तरायुषी अपामनीः केशमिधेय आभृतस्य मस्याम मधुमन्तन्त ऊर्मिम् वाजश्च मे प्रसवश्च मे प्रयातिश्च मे प्रसीतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे
श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्ताम् प्राणश्च मे पादश्च मे व्यानश्च मे सूच मे चित्तम् च महाधीतम् च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे रक्षश्च मे बलम् च मे यज्ञेन कल्पन्ताम् ओजश्च मे सहश्च म आत्मा च मे तनूश्च मे शर्मा च मे वर्मा च मेऽङ्गानि च मे स्थीनि च मे परोऽग्नेषु च मे शरीराणि च आयुश्च मे जल च मे यज्ञेन कल्पन्ताम् ज्येष्ठ्यम् च आधिपत्यम् च मे मन्युश्च मे भामश्च मे अमश्च मे अम्भश्च मे जेमा च मे महिमा च मे मरिमा च मे पृथिवा च मे वर्षिमा च मे द्राघिमा च मे वृद्धम् च मे वृद्धिश्च मे यज्ञेन कल्पन्ताम् सत्यम् च मे श्रद्धा च मे जगच्छ मे धनम् च मे विश्वम् च मे महश्च मे क्रीडा च मे मोदश्च मे जातम् च मे जनिष्यमाणम् च मे सूक्तम् च मे सुकृतम् च मे यज्ञेन कल्पन्ताम् वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च मे सुखम् च मे सुपथ्यम् च मरुद्धम् च मरुद्धिश्च मे क्लृप्तम् च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्ताम् यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वम् च मे महश्च मे संविच्च मे ज्ञात्रम् च मे क्षीरम् च मे लयश्च मे सूश्च मे प्रसूश्च मे यज्ञेन कल्पन्ताम् सञ्च मे मयश्च मे प्रियम् च मे कामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रवीणम् च मे भद्रम् च मे श्रेयश्च मे पसीयश्च मे यशश्च मे यज्ञेन कल्पन्ताम् ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतम् च मे मधु च मे सग्धिश्च मे तपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रम् च औद्भिद्यम् च मे यज्ञेन कल्पन्ताम् ऋतम् च मे मृतम् च मे यक्ष्मम् च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वम् च मे नमित्रम् च मे भायम् च मे सुखम् च मे सयानम् च मे शूषाश्च मे सुदिनम् च मे यज्ञेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टम् च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णम् च मे पूर्णतारम् च मे कुयावम् च मे क्षीतम् च मेऽन्नम् च मे शुश्च मे यज्ञेन कल्पन्ताम् व्रीहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गावश्च मे नावश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे यज्ञेन कल्पन्ताम् अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिकाताश्च मे वनस्पतायश्च मे हिरण्यम् च मे यश्च मे सीसम् च मे त्रपू च मे श्यामम् च मे लोहम् च मे यज्ञेन कल्पन्ताम् अग्निश्च आपश्च मे विरुधश्च मवोषधयश्च मे कृष्टपच्याश्च मे कृष्टपच्याश्च मे ग्राम्याश्च मे पशवा आरण्याश्च मे वित्तम् च मे वित्तिश्च मे भूतम् च मे भूतिश्च मे यज्ञेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे
अर्थश्च मे यामश्च मयित्या च मे गतिश्च मे यज्ञेन कल्पन्ताम् अग्निश्च महीन्द्रश्च मे सोमश्च महीन्द्रश्च मे सविता च महीन्द्रश्च मे सरस्वती च महीन्द्रश्च मे पूषा च महीन्द्रश्च मे बृहस्पतिश्च महीन्द्रश्च मे यज्ञेन कल्पन्ताम् मित्रश्च महीन्द्रश्च मे वरुणश्च महीन्द्रश्च मे धाता च महीन्द्रश्च मे त्वष्टा च महीन्द्रश्च मे मरुतश्च महीन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे यज्ञेन कल्पन्ताम् पृथिवी च महीन्द्रश्च मेऽन्तरिक्षम् च महीन्द्रश्च मे द्यौश्च महीन्द्रश्च मे समाश्च महीन्द्रश्च मे नक्षत्राणि च महीन्द्रश्च मे दिशश्च महीन्द्रश्च मे यज्ञेन कल्पन्ताम् अग्नेशुश्च मे रश्मिश्च मे अभ्यश्च मे दीपतिश्च मे उपाग्नेशुश्च मेऽन्तर्यामश्च महीन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे यज्ञेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वदीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे मातृवतश्च मे हार्योजनश्च मे यज्ञेन कल्पन्ताम् सृजश्च मे समसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिशवाणे च मे भूतवृच्छ आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे स्वगाकारश्च मे वभृतश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दीतिश्च मे दिदिश्च मे द्यौश्च मेऽङ्गुलायः शक्वारयो दिशश्च मे यज्ञेन कल्पन्ताम् व्रतम् च व्रतमश्च मे संवत्सरश्च मे तपश्च मे अहोरात्रे ऊर्वष्ठिले बृहद्रथन्तरे च मे यज्ञेन कल्पन्ताम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च मयेकादश च मयेकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च मयेकाभिज्ञशतिश्च मयेकाभिज्ञशतिश्च मे त्रयोभिज्ञशतिश्च मे त्रयोभिज्ञशतिश्च मे पञ्चाभिज्ञशतिश्च मे पञ्चाभिज्ञशतिश्च मे सप्तभिज्ञशतिश्च मे सप्तभिज्ञशतिश्च मे नवाभिज्ञशतिश्च मे नवाभिज्ञशतिश्च मयेकत्रिज्ञशच्च मयेकत्रिज्ञशच्च मे त्रयस्त्रिज्ञशच्च मे यज्ञेन कल्पन्ताम् चतस्रश्च मेष्टौ च मेष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विज्ञशतिश्च मे विज्ञशतिश्च मे चतुर्विज्ञशतिश्च मे चतुर्विज्ञशतिश्च मेष्टाविज्ञशतिश्च मेष्टाविज्ञशतिश्च मे द्वात्रिज्ञशच्च मे द्वात्रिज्ञशच्च मे षट्त्रिज्ञशच्च मे षट्त्रिज्ञशच्च मे चत्वारिज्ञशच्च मे चत्वारिज्ञशच्च मे चतुश्चत्वारिज्ञशच्च मे चतुश्चत्वारिज्ञशच्च मे अष्टाचत्वारिज्ञशच्च मे यज्ञेन कल्पन्ताम् त्रिभिश्च मे त्रवी च मे द्वितीयवाच्च मे द्वितीयौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्स च मे तुर्यवाच्च मे तुर्यौही च मे यज्ञेन कल्पन्ताम्
पटवाक् च मे पर्थौही च ममुक्षा च मे वशा च मे ऋषभश्च मे वेगश्च मे नड्वाग्गश्च मे धेनुश्च मे यज्ञेन कल्पन्ताम् वाजाय स्वाहा अप्रसवाय स्वाहा अपिजाय स्वाहा कृतभे स्वाहा वसवे स्वाहा हर्पताये स्वाहा अह्ने मुग्धाय स्वाहा मुग्धाय वैनग्यशिनाय स्वाहा विनग्यशिनान्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा यन्तेरान्वित्राय यन्तासि यमानः ऊर्जे त्वा वृष्ट्यै त्वा प्रजानाम् त्वाधिपत्याय आयोर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् यज्ञेन कल्पताम् वाक्यज्ञेन कल्पताम् मनो यज्ञेन कल्पतामात्मा यज्ञेन कल्पताम् पृष्ठम् यज्ञेन कल्पताम् ब्रह्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् ज्योतिर्यज्ञेन कल्पताग्रश्वर्यज्ञेन कल्पताम् स्तोमश्च यजुश्च ऋक्षसामा च मृगच्च रथन्तरम् च स्वदेवा अगन्मार्ता अभूम प्रजापतेः प्रजा अभूमवे स्वाहा सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिज्ञ सर्वतः स्मृत्वात्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदज्ञ सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषा नो यदन्नेनातिरोहति एतावानस्य महिमातो ज्याया अग्रश्च पूरुषः पादो अस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्वबुधैर्पुरुषः पादो अस्येह भवत्पुनः ततो विश्वम् व्यक्रामच्छासनानशने अभि ततो विराळाजायत विराजो अधिपूरुषः स जातो अत्यारिच्छत पश्चाद्भूमिमथो पुरः तस्माद्यज्ञात् सर्वहुतः सम्भृतम् वृषधाज्यम् पशुभ्यस्ताग्रश्चक्रे वायव्यानारण्याग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतर्चः सामानि जग्गिरे छन्दा अज्ञासि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त एकेचो भयदातः गावो जग्गिरे तस्माज्जाता अजावयाः तै यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमकृतः तेन देवा आयजन्त साध्यार्षायश्च ये यत्पुरुषम् यथा दुःखतिथा व्याकल्पयन् मुखम् किमस्यासीर्किम् बाहो किमूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यकृतः
ऊरो तदस्य यद्वैयस्य पद्भ्याज्ञशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षज्ञशीष्णोऽद्यौः समावर्तत पद्भ्याम् भूमिर्दिशस्राप्राप्तथा लोकाम् आकल्पयन् यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म युग्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्त समिधः कृताः देवा यद्यज्ञम् तन्वाना अबध्यन् पुरुषम् पशुम् यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्यः सम्भृतः पृथिव्यैरसा अस्च विश्वकर्मणः समावर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मत्यस्य देवत्वभाजनमग्रे वेदाहमेतम् पुरुषम् महान्तमादित्यवर्णम् तमासः परस्तात् तमेव विदित्वादि मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापातिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिम् परिपश्यन्ति धीरास्तस्मिन् गतश्चर्भुवनानि विश्वा यो देवेभ्य आतपाति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुजम् ब्राह्मम् जनयन्तो देवाग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा संवसे श्रीश्च ते लक्ष्मीश्च पत्न्या अहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनौ व्यात्तम् इष्णन्नीशानामम् मा ईशान सर्वलोकम् मा ईशाना तदेवाग्निस्तदा आदित्यस्तद्वायुस्तदु चन्द्रमाः तदेव शुक्रम् तद्ब्रह्म तदापस्तत्प्रजापतिः सर्वे निमेषा जज्ञिरे विद्युतः पुरुषा दधी नैनामूर्ध्वम् न तिर्यम् चन्न मध्ये परिजग्रभत् न तस्य प्रतिमा अस्ति यस्य नाम महद्यशाः हिरण्यगर्भ इत्येषः येषो ह देव प्रदिशो न सर्वाः पूर्वो ह जातः स उगर्भे अन्तः स एव जातः स च ऋष्यमाण प्रत्यञ्जना अस्तिष्ठति सर्वतो मुखः यस्मान्न जात इत्येषः वेनस्तत्त्वस्यन्निहितम् गुहासद्यत्र विश्वम् भवत्येकानीलम् तस्मिन्निदग्ने सञ्चपि चैति सर्वज्ञ स ओतः प्रोतश्च विभूः प्रजासु प्रदद्वो ओचेतमृतन्नु विद्वान् गन्धर्वो धाम विभृतम् गुहासत् त्रीणि पदानि निहिता गुहास्य यस्तानि वेद स पितुः पिता सत् स न बन्धुर्जनिता स विधाता धामानि वेद भुवनानि विश्वा
यत्र देवा अमृतमानसानास्तृतीये धावन्नध्यैरागन्ता परीत्य भूतानि परीत्य लोकान् परीत्य सर्वा अप्रतिशोतिशश्च उपस्थाय प्रथमजामृतस्यात्मनात्मानमभिसंविवेश परिद्यावा पृथिवी सद्य हित्वा परिलोकान् परिदिशः परिस्वाहा ऋतस्य तन्तुम् विततम् वितृत्य तदा पश्यत्तदा भवत्तदा आसीत् सदा सस्पतिमद्भूतम् प्रियमिन्द्रस्य काम्यम् सरिम् मेधामायासि खड्गस्वाहा याम् मेधाम् देवगणाः पितरश्चोपासते तया मध्यमेधयाग्ने मेधावीनम् कुरु स्वाहा इदम् मे ब्रह्मा नक्षत्रम् चोभे श्रियमश्नुताम् मयि देवा ददधु श्रियमुक्ता माम् तस्यै ते स्वाहा ॐ ऋचम् वाचम् प्रपद्ये मनोयजुः प्रपद्ये सामः प्राणम् प्रपद्ये चक्षुश्रोत्रम् प्रपद्ये वागोजः सहोजो मयि प्राणापानौ यन्मे यच्छिद्रम् चक्षुषो हृदयस्य मनसो वाति तृण्णम् बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य यस्पतिः कयानश्चित्र आभूवधूति सदा वृधः सखा कया सचिष्ठया भृता कस्त्वा सत्यो मदानाम् मग्नेष्टवत्सदन्धसः दृक्लाचीदारुजेवसु अभीषुडः सखीनामभिता चरित्रेणाम् शतम् भावास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दसे वृषन् कया स्तोतृभ्य आभारा इन्द्रो विश्वस्य राजति शन्नो अस्तुद्विपदे सञ्चतुष्पदे शन्नो मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णोरुक्रमः शन्नो वातः पवताग् शन्नस्तपतु सूर्यः शन्नः कनिक्रदद्देवः पर्जन्यो अभिवर्षतु अहानिशम्भवन्तु नश्चग्रात्रिप्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणा रातहौया सन्न इन्द्रापूषणा वाजसातौ समिन्द्रा सोमा सुविताय संयोः सन्नो देवीरभिष्टाय आपो भवन्तु पीतये संयोरभिश्रावन्तु नः स्यो न पृथिविनो भवान् रक्षरा निवेशानि यच्छानः सम्मासप्रथाः आपोहिष्ठामायो भुवस्ताना ऊर्जे दधातना महेरणाय चक्षासे यो वः शिवतामोरसस्तस्य भाजयते हनाः उशतीरेव मातराः तस्मा अरङ्गमामभोग्यस्य क्षयाय जिन्वाथा
आपो जनयथा जनः द्यौः शान्तिरन्तरिक्षज्ञ शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः धनस्पतयः शान्तिः शान्तिरेव शान्तिः धृते दृग्यः मामिश्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहम् चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते दृग्यः मा ज्योक्ते सन्द्रसी जीव्यासम् ज्योक्ते सन्द्रसी जीव्यासम् नमस्ते हरसे शोचिषे नमस्ते अस्त्वच्चिषे अन्याग्यस्ते अस्मत्तापन्तु हेतयः पावको अस्मभ्यग् शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्रमे नमस्ते भगवन्नस्तु यतस्वस्तमीहसे यतो यतः समीहसे ततो नो अभायम् कुरु सन्नः कुरु प्रजाभ्यो भायन्नः पशुभ्यः सुमित्रिया न आपवोषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु योऽस्मान् वेष्टियम् च वयम् विष्मः तक्षक्षुर्देवहीतम् पुरस्ताच्छुक्रमुच्चरत् पश्येव शरदः शतम् जीवेव शरदः शतज्ञे शृणुयाम शरदः शतम् ईशावास्यमिदज्ञे सर्वं यत्किञ्च जगत्याम् जगत् तेन त्यक्तेन भुञ्जीथामागृहत्कस्य स्विद्धनम् कुर्वन्नेवेह कर्माणि जिजीभिषेच्छतज्ञे समाः एवम् त्वयि नान्यथेतो अस्ति न कर्मा लिप्यते नरे असुर्यानामते लोका अन्धेन तमसावृताः ताग्गस्ते प्रेत्याभिगच्छन्ति एके च आत्महनो जनाः अनेजदेकम् मनसो जवीयो नैन देवा आप्नुवन् पूर्ववर्षात् तद्धावतोऽन्यानप्त्येति तिष्ठत्तस्मिन्नपो मातरिष्वा दधाति तदेजति तन्नेजति तद्दूरे तद्वन्तिके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य बाह्यतः यस्तु सर्वाणि भूतान्यात्मन्नेवानुपश्यति सर्वभूतेषु चात्मानम् ततो न विजुगुप्सते यस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानतः तत्र को मोहः कः शोक एकत्वमानुपश्यतः सपर्यगाच्छुक्रमाकायवौ व्रणमस्नाविरज्ञ शुद्धमपापविद्धम् कविर्मानीषी परिभूः स्वयम्भूर्याधानत्यथोऽर्थान् व्यदधाच्छाश्वतीभ्यः समाभ्यः अन्धन्तमप्रविशन्ति ये विद्यामुपासते ततो भूया इव ते तमो यवो विद्याया अज्ञरताः अन्यदेवाहुर्विद्ययान्यदाहुरविद्यया इति शुश्रुमधीराणां येनस्तद्वीचचक्षिरे
विद्याञ्च यस्तद्वेदोभयज्ञसः अविद्यया मृत्युम् तीर्त्वा विद्यया मृतमश्नुते अन्धम् तमप्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमो यभुसम्भूत्याग्रताः अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात् इति शुश्रुमधीराणायेनस्तद्वीचचक्षिरे सम्भूतिम् च विनाशम् च यस्तद्वेदोभयज्ञसः विनाशेन मृत्युम् तीर्त्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्यापीहितम् मुखम् तत्त्वम् पूषन्नपावृण सत्यधर्माय धृष्टये पूषन्नेकर्षेयमसूर्यप्राजापत्यम् यो हरस्मिन् समूहतेजो यत्ते रूपम् कल्याणतमम् तत्ते पश्यामि योऽसा वसौ पुरुषः सोऽहमस्मि वायुरनीरममृतमथेदम् भस्मान्तज्ञ शरीरम् ॐ क्रतोस्मरा कृतज्ञस्मर क्रतोस्मरा कृतज्ञस्मरा अग्नेन या सुपथा राये अस्मान् विश्वानि देववयुनानि विद्वान् योऽध्यस्मद्योहुराणमेनो भूविष्ठाम् तेन वा मुक्तिम् गृहेम ॐ अग्निमीळे पुरोहितं यज्ञस्य देवभृत्विजम् होतारम् रत्नधातामम् इषेत्वोर्जेत्वा आदायवस्था देवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे अग्नायाहि वीतये गृणानो हव्यतादये निहोता सत्सि बर्हिषि सन्नो देवीरभिष्टाय आपो भवन्तु वीतये संयोरभिश्रावन्तु नः सप्तास्य आसन् परिधयस्त्रिः सप्त समिधः कृताः देवा यद्यज्ञम् तन्वाना अभद्रन् पुरुषम् पशुम् यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनाकम् महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः तद्विष्णा परमम् पदज्ञ सदा पश्यन्ति सूरयाः दिवि इव चक्षुरातातम् तद्विप्रासो विपन्यवो जागृवाग्न्यसः समिन्धते विष्णोर्यत्परमम् पदम् जनकोहभैरेहो बहुदक्षिणेन यज्ञेने चेदत्र कुरु पञ्चालानाम् ब्राह्मणा अपि समेता बभूवस्तस्य जनकस्य वैदेहस्य विजिज्ञासा बभूव कस्वितेषाम् ब्राह्मणानामनूजानतम इति सह गवाग्सहस्रमवरोध दश पादा एकैकस्य शृङ्गयोराबद्धा बभूवुः तान्होवाच ब्राह्मणा भगवन्तो यो वो ब्रह्मिष्ठ
स एताग उत जताभिति देह ब्राह्मणा न तदृशु रथः याज्ञवल्क्यः स्वमेव ब्रह्मचारिणमुवादयिताः सोम्योदजसामश्रवा इति दाहोदाचकार देह ब्राह्मणा चुक्रुधुःकथन्न ब्रह्मिष्टो ब्रुवीतेऽत्यथः जनकस्य वैदेहस्य होताश्वलो बभूव सहैनम् पप्रच्छत्वम् नु खलु नो याज्ञवल्क्य ब्रह्मिष्ठोऽसि इति सहोवाच नमो वयम् ब्रह्मिष्ठाय कुर्मो गोकामाये भवयज्ञस्म इति तज्ञेह तत एव प्रष्टुम् दद्रे होताश्वलः ॐ पूर्णमदः पूर्णमिदम् पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ